సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడపు పొడి ఛాయ పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ ఉదయిస్తూ భానుడు ఉల్లి పువ్వు ఛాయ ఉల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ ఉదయిస్తూ భానుడు ఉల్లి పువ్వు ఛాయ ఉల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ గడి ఎక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకరి ఛాయ గడి ఎక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకరి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ జామెక్కి భానుడు జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి ఛాయ జామెక్కి భానుడు జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ మధ్యాహ్న భానుడు మల్లె పువ్వు ఛాయ మల్లె పువ్వు మీద మంకెన్న ఛాయ మధ్యాహ్న భానుడు
हरिसूर्यनारायण श्रीसूर्यसहस्रनामस्तोत्रम् ॐ विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मासु महाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणः शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधु दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिदाता विधाता कृतमङ्गलः कपर्ती कल्पपात्रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम्बरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जियो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनाम्बरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृत्तिनकृद्देवो देवदेवो दिवः
बृहस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेता परावरः परापरज्ञस्तरणीरंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधुरासुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगोवरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकलोकनमस्कृतः कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतत्तनो धन्यो हयगो वाग्विशारदः श्रीमान् शशिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथी हिरण्यरेता सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मन्धाता कल्मषापहः तमोग्नोध्वान्तः वह्निर्होतान्तकरणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो नित्यरतः सुरेशः सुरपूजितः अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पज्जन्योऽग्निस्थितिस्थेयः स्थविरोधः निरञ्जनः प्रद्योतनोरथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतां पतिः मरुत्वान्दहनस्त्वष्टा भगो भर्गोर्यमाकपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गगामी दिग्मांसुर्घर्मांसुर्दीप्तदीधितिः सहस्रदीधिप्रज्ञः सहस्रांशुद्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानोजितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारस्थितिमान् केतुमान्नभः अनाद्यं तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहत्ता संयमो यमः प्रणतातिहरो वायुसिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिषहो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणं कलतां वरः आरोग्यकारणं सिद्धिर्वृद्धिर्वृत्तिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् भ्रत्नो बुधो महान् प्राणवान् धृतिमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांसुर्विद्योतनोद्योतः सहस्रकिरणः कृते केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यातिहरो होता खग्द्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः
कल्याणः कल्याणकरः कल्यकरः कविः कल्याणकृत्कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवच्चावच्चसोज्ज्वलः वच्चस्वी वच्चसामेशस्त्रैलोक्येशोऽवसानुगः तेजस्वी सुयशावर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिराशुगो गतिमान् खगः गोपतिग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोज्ञो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिज्ञविशेषकः शिष्टाचारः शुभाचारः स्वचाराचारतत्परः मन्दारो माठरो वेणुक्षुधापक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरेयांसुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणि ध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावत्तो युगाधिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धितो नलः बलभृत्बलदो बन्धुर्मतिमान् बलिनाम्बरः अनङ्गो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासः कृष्णवासा दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलधृक्भास्वान् मोक्षहेतुरयोनिजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्ता तरणिर्वेगवान् कस्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरेशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरो जितरिपुः सुजनोरुणसारथिः कुनासी सुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपति ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतात्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशु क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्रतितः प्रयत्नात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वः स्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निद्वन्द्वोद्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालु सूक्ष्मदिक् शान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रियकृद्धाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्ररथ एकाकी सप्तसप्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः
निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः वसुमान् वासवः स्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वमोङ्कारस्थिषु संस्थितः सङ्कल्पयोनिर्दिनकृत् भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जिनानन्दो नरो नारायणो बुधः सन्देहनाशनो वायुद्धन्वी सुरनमस्कृतः विग्रहे विमलो बिन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद्विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णवत्मासुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्ताचिः सप्ततुरगः सप्तलोकनमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमना शोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमे प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखे सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपनः आतपस्तपसाम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्तः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनः सर्वखर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोनुत्तरस्तापि अवाक्पतिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनः क्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतो गुरुर्मृत्युद्धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत्परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्छेता संसारार्णवतारकः सप्तजिह्वः सहस्राची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपोयूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकदृक्महोत्साहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृतां वरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्रक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः साङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठे च नाकपाले दिवि स्थितः वदान्यो वासुकिर्वैद्या आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटी पद्महस्तो हिमां शुभृत् सितः प्रसन्नवदनः पद्मोदरणिभाननः सायं दिवा दिव्यवपुरनित्येशो महालयः महारथो महानेशेषः सत्वरजस्तमः धृतातपत्रप्रतिमो विमर्शे निर्णयस्थितः अहिंसकः शुद्धमतिरद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहरवपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियशब्दकरो ग्रहे शस्तिमिरापहः सैंहिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपोदीतिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथः स्वर्णशरीरधृक्
निरालम्बो गगनगो धर्मकर्म प्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राजदायी रमणीयगुणो नृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहत्ता भगवानप्रमेयपराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः। इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रम्। श्रीसूर्यकवचस्तोत्रम्। याज्ञवल्क्य उवाच शृणुष्व मुनिसातोलसूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणि पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्रीमद्याज्ञवल्क्यमुनिविरचितं श्रीसूर्यकवचस्तोत्रम्। श्रीसूर्यकवचम् त्रैलोक्यमङ्गलम्। श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनात् धारणात् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यशारोग्यमोक्ष
शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिस्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनम् कुष्ठादिरोगशमनं महाव्याधिविनाशनम् त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालान् द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः सपरो मे प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्बत्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि इति श्रीब्रह्मयामले त्रैलोक्यमङ्गलं नाम श्रीसूर्यकवचम् श्रीसूर्यकवचम् जगद्विलक्षणम् बृहस्पतिरुवाच इन्द्रशृणु प्रवक्ष्यामि कवचं परमाद्भुतम् यच्छ्रुत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिम् यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परशिष्याय दत्त्वा मृत्युमवाप्नुयात्
जगद्विलक्षणस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरस्वयं व्याधिप्रणाशे सौन्दर्ये विनियोगप्रकीर्तितः सत्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं श्री सूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रकपालं मे सदावतु ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम् चक्षुर्मे पातु सूर्यश्च तारकं च विकत्तनः भास्करो मे धरं पातु दन्तां दिनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च मिहिरश्च सदा स्कन्धे जङ्घे पूषा सदावतु वक्षः पातु रविः सस्वन्नाभिं सूर्यः स्वयं सदा कंकालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा भ्रत्नः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्गं पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरम् जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभम् पुरा दत्तं च मनवे पुलस्त्येन तु पुष्करे मया दत्तं च तुभ्यं तद्यस्मै कस्मै न देहि भोः व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवानरोगी श्रीमाश्च भविष्यति न संशयः लक्षवर्षः हविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचमुज्ञात्वा यो मूढो भास्करं यजेत् दशलक्षप्रजप्तोऽपि मन्त्रसिद्धिर्न जायते इति श्रीब्रह्मवैवर्ते महापुराणे गणपतिखण्डे 19विंशोऽध्याये बृहस्पति